वंदे संस्कृत मातरम सर्वेभ्यः सुप्रभातम्। कलियुगाब्दे पंचसहस्र एकशत द्वाविंशतितमे वर्षे श्री शार्वरी नाम संवत्सरे दक्षिणायने शरदृतौ अधिकाश्वयुजमासे शुक्लपक्षे दशमी तिथेः अर्थात् विंशत्युत्तर द्विसहस्र वर्षस्य सेप्टेम्बर मासस्य षड्विंशति दिनांकस्य शनिवासरस्य वार्तानां भवतां सर्वेषां हार्दं स्वागतम्। इयं संस्कृत भारती तेलंगाणा। संप्रति वार्ताः श्रूयन्ताम् प्रवाचिका श्रीपूर्णा नूकला, वार्ता संपादकः श्री सामल मोहनवर्यः। अद्यतन वार्ताः। देशस्य आर्थिक स्थितेः संवर्धनाय आत्मनिर्भर भारत योजना मोदी महोदयस्य सर्वोत्तम प्रयत्नः इति अंतर्जातीय द्रव्य निधि संस्था IMF उन्नताधिकारी श्रीमान् रैस्वर्यः प्रशंसाम् अकरोत्। एतया योजनया भारते विद्यमानानां बहूनां कर्मागाराणां सप्रयोजनं जातम् इत्यपि अकथयत्। दिनदिनं जनेषु करोना भीतिः अपगच्छति, तस्मात् भारते रेल्यान प्रयाणार्थं जनाः सुमुखतां दर्शयन्ति। तेलुगु राज्ययोः आगामि चतुर्मास पर्यन्तं दसरा दीपावली संक्रांति पर्वदिनानां सन्दर्भे प्रयाणार्थं रेल्यानेषु एतावता सर्वाणि आरक्षणानि समाप्तानि। अधुना निरीक्षणचीटिकाः अपि नोपलभ्यन्ते। पञ्चाशीत्यधिक एकशत दिनानन्तरं ह्यः भाग्यनगरे केवलं 25% नगरीय लोकयानानि आरब्धानि। करोना सर्वविध नियमान् अनुपालयन्तः कर्णाटक महाराष्ट्र राज्यद्वयं प्रति अपि लोकयानानि चालयितुं आरटीसी अधिकारिणः अचिन्तयन्। तेलुगु चलचित्र गीतानां प्रमुख नेपथ्य गायकः चतुस्सप्ततिः वर्षीयः श्रीमान् बालसुब्रह्मण्यं महोदयः ह्यः मध्याह्ने अनारोग्य कारणात् दिवंगतः। करोना कारणात् गत आगस्ट चतुर्थ दिनांकारभ्य चेन्नई MGM वैद्यालये चिकित्सां स्वीकुर्वन् आसीत्। करोनातः विजयं प्राप्य अन्य समस्याभिः आरोग्यं क्षीयमानः अकस्मात् ह्यः स्वर्गस्थः अभवत्। बालुवर्यस्य मरण वार्तां श्रुत्वा तेलुगु चलच्चित्र प्रमुखाः राजनैतिक प्रमुखाश्च अप्रसन्नतां प्राकटयन्। अयं महोदयः षोडश भाषासु प्रायः 40,000 गीतानि गीत्वा भारतस्य एव गानगन्धर्वः अभवत्। करोना आगमनात् पूर्वं अनावश्यक वस्तूनां क्रयणार्थं जनाः अधिक व्ययं कुर्वन्ति स्म, किन्तु इदानीं निरुद्योगवर्धनेन भारतीयेषु प्रति 10 जनेषु 9 जनाः व्ययं कर्तुम् अग्रे न यान्ति, अर्थात् बहु जागरूकतया व्ययं कुर्वन्ति इति स्टैंडर्ड चार्टर्ड बैंक सर्वेक्षणे अभिज्ञातम्। कलियुग वैकुंठं तिरुमल क्षेत्रे ह्यस्तन सालकट्ल ब्रह्मोत्सवेषु श्री श्रीनिवासः भक्तेभ्यः सूर्यप्रभावाहनस्य उपरि दर्शनम् अददात्। सन्निधितः कल्याणमण्डपं प्राप्य मलयप्पस्वामी शंखु चक्रं गदा अभयहस्तं च धृत्वा भक्तेभ्यः अभयप्रदानम् अकरोत्। तिरुमल तिरुपति देवस्थानं गुडिको गोमाता नाम्ना नूतन योजनां प्रारब्धुं निर्णयं स्व्यकरोत्। एतां योजनां आंध्र तेलंगाणा कर्नाटक राज्यानां 28 प्रमुख देवालयेषु अनुपालयितुं प्रयतते। अग्रे एतया योजनया देवालयेभ्यः मठेभ्यः पीठेभ्यः वेदपाठशालाभ्यः च टीटीडीगाः प्रदास्यति इति विशेषः इति वार्ताः। साम्प्रतम् एकं सुभाषितं शृणुमः। शरीरस्य गुणानां च दूरमत्यन्तमन्तरम् शरीरं क्षणविध्वंसी कल्पान्तस्थायिनो गुणाः। अर्थात् शरीरगुणयोर्मध्ये महदन्तरं वर्तते। शरीरं अल्पकाले एव मृत्युना नश्यति, किन्तु गुणाः कल्पान्तपर्यन्तं सर्वेषु जनेषु स्मृतिरूपेण तिष्ठन्ति। अर्थात् गुणानां कारणेन कीर्तिः च
चरितञ्च क्षयं न प्राप्नुतः। नमस्कारः। संस्कृतभारतं समर्थभारतं।